श्रीगुरुभ्यो नमः। ख्यातिपञ्चकम् इति विषयः। ज्ञानं द्विविधं वर्तते। प्रमात्मकं ज्ञानं, भ्रमात्मकं ज्ञानम् इति। तत्र भ्रमात्मकज्ञानस्य ख्यातिरिति व्यपदेशः शास्त्रग्रन्थेषु दृश्यते। तत्र ख्यातिः इति या वर्तते सा पञ्चधा वक्तुं शक्यते। दार्शनिकाः ख्यातिविषये बहुधा विप्रतिपद्यन्ते। तत्र एका कारिका स्मर्यते, आत्मख्यातिरसत्ख्यातिः अख्यातिः ख्यातिरन्यथा तथा अनिर्वचनीयख्यातिः इत्येतत् ख्यातिपञ्चकम् इति। एवं ख्यातीनां विषये भेदाः वर्तन्ते। तत्र चित्सुख्यामपि ख्यातिविषयः उक्तः वर्तते। तत्र चित्सुख्यां ख्यातिविषये उच्यमाने सत्ख्यातिः, असत्ख्यातिः, सदसत्ख्यातिः, सदसदनिर्वचनीयख्यातिः इत्येवं रूपेण ख्यातिविषये प्रपञ्चः कृतः वर्तते। तत्र अख्यातिः तावत् प्राभाकराणां मतं वर्तते। एवम् आत्मख्यातिः असत्ख्यातिश्च बौद्धानाम्, अन्यथाख्यातिः इति नैयायिकानां, मीमांसकैकदेशिनां भाट्टानामपि वर्तते। एवम् अनिर्वचनीयख्यातिः इति वेदान्तिनां वर्तते। एवं रूपेण ख्यातिविषयः इह उक्तः अस्ति। तर्हि अत्र आदौ अस्माभिः विचारणीयः अंशः इत्युक्ते आत्मख्यातिः, असत्ख्यातिः, अख्यातिः ख्यातिरन्यथा इत्यादिषु ख्यातिषु कः विषयः अत्र चर्चनीयः इत्युक्ते सत्ख्यातिः, असत्ख्यातिः, सदसत्ख्यातिः, सदसद्भ्याम् अनिर्वचनीयख्यातिः इति चतुर्धा अत्र विभागः यः प्रदर्शितः अस्ति चित्सुख्यां, तत्र काः काः ख्यातयः कुत्र कुत्र अन्तर्भवन्ति इत्येतत् प्रथमतया अस्माभिः द्रष्टव्यं भवति। तत्र सत्ख्यातिः इत्यत्र वयं प्रथमतया पश्यामः। तत्र सत्ख्यातिः नाम अन्यथाख्यातिः सत्ख्यातिः एव। कथम् अन्यथाख्यातिः सत्ख्यातिः इति उच्यते? चित्सुख्यां प्रदर्शितसत्ख्यातौ एव अन्यथाख्यातिः अन्तर्भवति इति कथम् इति प्रश्ने कृते तत्र उच्यते, आपणादौ विद्यमानमेव रजतं सदेव हि रजतं ज्ञानलक्षणप्रत्यासत्या इह उच्यते। अर्थात शुक्तौ उच्यते। तर्हि सदेव हि रजतम् अत्र प्रतीयते। आपणस्थं सदेव हि रजतम् अत्र शुक्तौ प्रतिभासते इति सद्रूपस्यैव रजतस्य इह शुक्तौ आरोपः क्रियमाणः इति कृत्वा एव इह सत्ख्यातिः एव वर्तते। अर्थात् अन्यथाख्यातिः कथं निरूपयितुं शक्यते इत्युक्ते, अन्यत्र आपणादौ विद्यमानस्य रजतस्य इह आरोपः क्रियते इति अन्यत्र विद्यमानस्य अत्र आरोपः एव अन्यथाख्यातिः। तर्हि चित्सुख्यां ख्यातिविषये प्रपञ्चमाने अन्यथाख्यातिः या वर्तते सा एव ख्यातिः सत्ख्यातिः इति उच्यते। कारिकानुसारेण अन्यथाख्यातिः नाम एवं रूपेण तस्य विवरणं कर्तव्यं भवति। तर्हि अन्यथाख्यातिः इति नैयायिकानां वर्तते। एवमेव भाट्टानामपि अयमेव आशयः अस्ति इति एवम् इदं दृष्टं। ततः अग्रिमा ख्यातिः
इतः परं कारिकानुसारेण वयं ख्यातीनां विषये प्रपञ्चनं कुर्मः। तत्र आत्मख्यातिः इति बौद्धानां वर्तते। तत्र बौद्धाः चतुर्विधाः वर्तन्ते: सौत्रान्तिकाः, वैभाषिकाः, माध्यमिकाः, योगाचाराः इति। तत्र आत्मख्यातिः तावत् योगाचाराणां विज्ञानवादिनां मतं वर्तते। तर्हि एते किं वदन्ति इत्येतत् प्रथमं पश्यामः। समेषां बौद्धानां मते पदार्थानां क्षणिकत्वं तु अङ्गीक्रियते एव, परन्तु क्वचित् भेदः वर्तते इति आदाय अत्र मतभेदाः प्रकल्पिताः सन्ति। तत्र प्रथमं मतं सौत्रान्तिकानां भवति, परन्तु इह तावत् चर्चनीयः अंशः इत्युक्ते योगाचाराणां मतं। तर्हि योगाचाराणां मते विज्ञानव्यतिरिक्तं किमपि अन्यद् नास्ति इति एतेषाम् अभिप्रायः वर्तते। योगाचाराणां विज्ञानवादिनाम् अभिप्रायः वर्तते। तर्हि विज्ञानव्यतिरिक्तस्य प्रमेयजातस्य क्वचित् प्रमेयत्वव्यवहारः न भवति, प्रत्युत विज्ञानारूढस्येव नीलपीतादिकस्य एव भवति इति एतेषां निरूपणम्। अर्थात् विज्ञानम् एव सर्वं वर्तते, विज्ञानव्यतिरिक्तम् अन्यत् किञ्चित् नास्ति। तर्हि इदानीं रजतं यत् शुक्तौ आरोप्यमाणं तद्रजतं विज्ञानरूपं, विज्ञानरूपमेव रजतं तत्र शुक्तौ आरोप्यमाणम् इति कृत्वा तच्च विज्ञानम् आत्मा एव, तर्हि आत्मख्यातिः इति एतेषाम् अभिप्रायः। आत्मनः एव ज्ञानं वर्तते, अतः बौद्धेन आन्तरं यत् ज्ञानस्वरूपत्वं तद् बहिः भवति इति कृत्वा बाह्यत्वं केवलं बाधते इति वक्तव्यम् आपतति। तर्हि ज्ञानम् आत्मा, यत् ज्ञानं ज्ञानस्वरूपं यद्वर्तते तदेव हि रजतं वर्तते, तदेव हि शुक्तिः अपि वर्तते। अन्यत् किञ्चित् ज्ञानभिन्नं कश्चन पदार्थः नास्ति इत्येव एतेषां मतं। तर्हि किं जातम्? अत्र शुक्तौ रजतम् अध्यस्यते अथवा शुक्तौ रजतभ्रमः भवति इत्यत्र किं बौद्धानां मतम् इति प्रश्ने अत्र रजतं यत् वर्तते तत् ज्ञानरूपं चेत् तद् अन्तः भवति, आन्तरं भवति, परन्तु इह रजतस्य बहिः आरोपः क्रियमाणः अस्ति इति कृत्वा बाह्यत्वं केवलम् अत्र आरोप्य विषयः। तर्हि बाध्यमानः अपि विषयः यः सः एव अत्र आरोप्यते इति। तर्हि किमत्र आरोप्यमाणं? बाह्यत्वं केवलम् आरोप्यमाणं। तर्हि अनन्तरमपि बाध्यते कः विषयः इत्युक्ते बाह्यत्वम् इत्येव विषयः, न तु रजतम् इति विषयः। तर्हि इदानीम् एकम् अस्माभिः सम्यक् निदर्शनं द्रष्टुं शक्यते यत् नैयायिकानां, भाट्टानां, योगाचारबौद्धानां त्रयाणाम् अपि मते कुत्रापि रजतं नैव बाध्यते। तस्मात् रजतं न मिथ्या। तर्हि कः मिथ्या पदार्थः इति चेत् नैयायिकानां, भाट्टानां च मते तत्संसर्गः मिथ्या। यतोहि तत्संसर्गः एव बाध्यते इति कृत्वा। योगाचारबौद्धानां मते तु बाह्यत्वम् एव मिथ्या, यतोहि बाह्यत्वम् एव अत्र बाध्यते इति कृत्वा। एवं रूपेण नैयायिकानां, भाट्टानां, बौद्धानां च योगाचारबौद्धानां च मतं दृष्ट्वा अस्माभिः अग्रिमं मतं द्रष्टुं गम्यते असत्ख्यातिः इति। असत्ख्यातिः नाम बौद्धानामेव मतं, परन्तु बौद्धेषु अपि ये माध्यमिकाः वर्तन्ते, माध्यमिकबौद्धाः वर्तन्ते, सर्वशून्यवादिनः ये बौद्धाः वर्तन्ते, तेषाम् इदं मतं वर्तते यत्
असत्ख्यातिः इति। अधिष्ठानमपि असत्वम् अध्यस्यमानस्यापि असत्वम्। अधिष्ठानमपि असत् अध्यस्यमानमपि अध्यस्यमानस्यापि असत्वम् इति सर्वस्यापि बाधः उच्यते इति एतेषां मते वर्तते। तर्हि यदिदम् अधिष्ठानरूपं शुक्तिः इति तस्यापि असद्रूपत्वमेव वर्तते, यतोहि सर्वशून्यवादिनः एते वर्तन्ते। शुक्तिरपि एकः पदार्थः अस्ति इत्यपि नाभ्युपगच्छन्ति, सर्वमपि शून्यमेव। सर्वमपि शून्यमित्यस्य का अर्थः? असदेव इत्यर्थः। तर्हि शुक्तिः या वर्तते सापि असद्रूपा एव इत्यर्थः। शुक्तौ यद्रजतम् आरोप्यमानं तदपि असदेव इत्यर्थः। तर्हि असत् पदार्थस्य सर्वस्यापि बाधः उच्यते इत्येव एतेषां मतम्। अतः एतेषाम् असत्ख्यातिः, असतः रजतस्य एव अत्र बाधः उच्यते इति असत्ख्यातिवादिनः एते बौद्धाः शून्यवादिनः भवन्ति। एवम् एते असत्ख्यातिवादिनः इति अस्माभिः चुत्सुख्याम् अपि द्रष्टुं शक्यते। सत्ख्यातिवादिनः तु तत्र नैयायिकाः भाट्टाः उपस्थिताः। सत्ख्यातिवादे तु एतौ द्वौ उपस्थितौ। एवमेव असत्ख्यातिवादे तु बौद्धाः शून्यवादिनः उपस्थिताः, तथैव मध्ववेदान्तिनः अपि अत्र उपतिष्ठन्ते। एतेषां मते किम् इत्युक्ते अधिष्ठानं तु सदैव भवति, परन्तु असदेव तत्र भासते इति एतेषां मतं मध्ववेदान्तिनां। तर्हि शून्यवादिनां यद् मतं तत् समरूपं मध्ववेदान्तिनां मतं वर्तते इति कृत्वा मध्ववेदान्तिनामपि कीदृशख्यातिवादः वर्तते इत्युक्ते असत्ख्यातिवादः एव वर्तते। असद्रूपस्यैव पदार्थस्य अत्र आरोपः। तर्हि बौद्धानां शून्यवादिबौद्धानां मध्ववेदान्तिनाञ्च कः भेदः इति चेत् तत्र अयं भेदः वक्तव्यः यत् शून्यवादिबौद्धानां मते सर्वमपि असत् एव भवति, मध्ववेदान्तिनां तु अधिष्ठानं तु सदैव भवति, परन्तु तत्र आरोप्यमाणं यद्वर्तते तत्तु असदेव भवति इति। एवं रूपेण असत्ख्यातिवादः निरूपितः। ततः अग्रे अख्यातिः इति। अख्यातिः नाम ख्यातिरेव नास्ति, भ्रमात्मकं ज्ञानं लोकेन एव नास्ति इत्येवं रूपेण वक्तुम् आगच्छन्ति भाट्टाः, प्राभाकरमीमांसकाः। अत्र प्राभाकरमीमांसकानां मतम् इत्थं वर्तते, इदं रजतम् इति भ्रमात्मकं ज्ञानमेव न। तर्हि किम् इति पृष्टे इदम् इति अन्यत् किञ्चित् ज्ञानं, रजतमिति अन्यत् किञ्चित् ज्ञानम्। इदमिति प्रत्यक्षात्मकं ज्ञानम्, इदमः प्रत्यक्षगतम् इति श्लोकमनुरुन्ध्य अत्र इदमिति ज्ञानं प्रत्यक्षात्मकं ज्ञानं, रजतमिति ज्ञानं तु स्मृत्यात्मकं ज्ञानम्। तर्हि इदं रजतम् इति अत्र ज्ञाने ज्ञानद्वयं वर्तते, प्रत्यक्षात्मकम् एकं, स्मृत्यात्मकञ्च अपरम्। तयोः प्रत्यक्षात्मकज्ञानस्मृत्यात्मकज्ञानयोः मध्ये यः भेदः वर्तते सः भेदः एतावता अनेन न गृहीतः अस्ति। तर्हि भेदः न गृहीतः इति तावता एव इदं भ्रमात्मकं ज्ञानम् इति तथा किमर्थं वदति? न वक्तव्यं। भेदः न गृहीतः तावदेव। भेदः न गृहीतः इति तावता भ्रमात्मकम् इति वक्तुं शक्यते वा? नैव वक्तुं शक्यते। एवं रूपेण एते भ्रमात्मकं यत्किञ्चित् ज्ञानमेव नास्ति इत्येवं रूपेण अख्यातिवादिनः प्राभाकरमीमांसकाः निरूपयन्ति।
तर्हि एतावता सत्ख्यातिवादः असत्ख्यातिवादः अनन्तरं प्राभाकराणाम् अख्यातिवादः च समाप्तः। तत्र यथा कारिकानुसारेण वयं गच्छामः तथा सति अन्यथा ख्यातिवादः आत्मख्यातिवादः अनन्तरम् असत्ख्यातिवादश्च समाप्तः। अनन्तरम् इदानीम् अख्यातिरपि समाप्ता। तर्हि अधुना अवशिष्टख्यातिः इत्युक्ते अनिर्वचनीयख्यातिः। अनिर्वचनीयख्यातिविषये वयं पश्यामः। तत्र अद्वैतवेदान्तिनः ये वर्तन्ते ते तावत् अनिर्वचनीयख्यातिम् अभ्युपगच्छन्ति। तत्र पुरतः भासमानं यद्रजतं तत् रजतं सदसद्विलक्षणम् इति एते वदन्ति। कुतः? सत्तु न, यतोहि अबाध्यमानः सः पदार्थः न, यतोहि अग्रे नेदं रजतमिति ज्ञानेन इदं रजतमिति ज्ञानं तु बाध्यते एव इति। अस्तु असद्रूपः पदार्थः वा इदं रजतम् इति चेत् तदपि न, यतोहि असत्वं कदापि न प्रतीयते। परन्तु इदं रजतं तु प्रतिभासमाने तु प्रतीयमानमेव वर्तते। अतः सदपि न असदपि न सदसद्रूपम् इति चेत् सदसद्रूपः कश्चन पदार्थः एव भवितुं नार्हति विरोधात्। अतः सदसद्भ्याम् अनिर्वचनीयं किञ्चित् पदार्थः अयमस्ति। किञ्चित् पदार्थः इति भवितुमर्हति, यतोहि किम् इति अव्ययशब्दः अयं वर्तते। एवञ्च अत्र सदसद् अनिर्वचनीयः अयं पदार्थः भवति इति कृत्वा सदसद्भ्याम् अनिर्वचनीयख्यातिः इति अद्वैतवेदान्तिनां वर्तते। एवं ख्यातीनां विषये प्रपञ्चः कृतः अस्ति। तत्र इतोपि एकः विशेषः वक्तव्यः अस्ति रामानुजाचार्याणां। वास्तविकमेव रजतं तत्र पुरतः विद्यते इति एते कथयन्ति। यत्र यत् सादृश्यम् अनुभूयते तत्किञ्चित् अंशेन रजतम् अस्त्येव इति शुक्तौ रजतमिति स्थले भूयांसः शुक्त्यवयवाः सन्ति, अल्पीयांसः रजतावयवाः अपि सन्ति इति तथा रूपेण एतेषां मते सत्ख्यातिः एव इष्यते। अर्थात् साक्षात् रजतमेव, वास्तविकं रजतमेव वर्तते इति एतेषां मतम्। तर्हि इयं शुक्तिः इदं रजतमिति कथं भेदः इति पृष्टे रामानुजाचार्याः वदन्ति, तत्र भोः शुक्तौ तु साक्षात् शुक्तेः एव अवयवाः अधिकाः वर्तन्ते, रजते तु किञ्चित् न्यूनाः वर्तन्ते। तस्मात् कारणात् एव अल्पीयांसः रजतावयवाः अत्र शुक्तौ वर्तन्ते, रजते तु अल्पीयांसः शुक्त्यवयवाः सन्ति, परन्तु उभयत्र उभयावयवाः सन्त्येव। शुक्तौ रजतावयवाः सन्ति, परन्तु शुक्त्यवयवाः अधिकाः सन्ति, रजतावयवाः न्यूनाः सन्ति। रजते तु शुक्त्यवयवाः सन्ति, परन्तु रजतावयवाः अधिकाः सन्ति, शुक्त्यवयवाः न्यूनाः सन्ति। तस्मात् कारणात् शुक्तिं दृष्ट्वा एव रजतस्य प्रतिभासो भवति। तर्हि तत्र रजतं वर्तते, वास्तविकमेव रजतं वर्तते इति एतेषाम् अभिप्रायः रामानुजाचार्याणां वर्तते। एवं रूपेण ख्यातिविषयः इदानीं प्रपञ्चितः अस्ति। अत्र यत् स्लैड्स् रूपेण भवन्तः द्रष्टुं शक्नुवन्ति तत्र मया लिखितं भविष्यति, तदनुसारेण अपि भवन्तः साहाय्यं स्वीकर्तुम् अर्हन्ति। धन्यवादाः।